ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते यत्किञ्च जगत्यां जगत् तेन त्यक्तेन भुञ्जीतामाहृदः कस्य स्विद्धनम् कुर्वन्नेवेहकर्माणि जिजीविषेच्छदग्ने समाः एवं त्वयि नान्यथेतोऽस्ति न कर्म लिप्यते नरे असुर्यानामते लोका अन्धेन तमसावृताः ताग्रस्ते प्रेत्याभिगच्छन्ति ये के च आत्महनो जनाः अने जदेकं मनसो जवीयोरैनद्देवा आप्नुवन् पूर्वमर्षत् तद्धावतोऽन्यानत्येति तिष्ठत्तस्मिन्नपो मातरिश्वा दधाति तदेजति तन्नेजति तद्दूरे तद्वन्तिके तदन्तरस्य सर्वस्य तदु सर्वस्यास्य बाह्यतः यस्तु सर्वाणि भूतान्यात्मन्नेवानुपश्यति सर्वभूतेषु चात्मानन्ततो न विजुगुप्सते यस्मिन् सर्वाणि भूतान्यात्मैवाभूद्विजानतः तत्र को मोहकशोकैकत्वमनुपश्यतः सपर्यगाच्छुक्रमकायमौरणमस्नाभिरग्शुद्धमपापविद्धम् कविर्मणीषी परिभोस्वर्यम्भोरातथ्यतोऽर्थान्व्यदधाच्छाश्वतीभ्यः समाभ्यः अन्धं तमः प्रविशन्ति ये विद्यामुपासते ततो भूय इव ते तमोयवो विद्यायाज्ञरताः अन्यदेवाहुर्विद्ययान्यदाहुरविद्यया इति शुश्रुमधीराणायेनस्तद्बीजचक्षिरे विद्याञ्च विद्याञ्च यश्चद्वेदोभयज्ञसः अविद्यया मृत्युं तीर्त्वा विद्यया मृतमश्नुते अन्धं तमः प्रविशन्ति ये सम्भूतिमुपासते ततो भूय इव ते तमोयवु सम्भूत्याग्रताः अन्यदेवाहुः सम्भवादन्यदाहुरसम्भवात् इति शुश्रुमधीराणायेनस्तद्वीचचक्षिरे सम्भूतिं च विनाशं च यस्तद्वेदोभयज्ञसः विनाशेन मृत्युं तीर्त्वा सम्भूत्यामृतमश्नुते हिरण्मयेन पात्रेण सत्यस्यापि हितं मुखम् तत्त्वं पोषन्नपारेण सत्यधर्माय दृष्टये पोषन्नेकर्षेयमसूर्यप्राजापत्यव्योहरश्मि समोहरे जोयत्ते रूपं कल्याणतमन्धत्ते पश्यामि योऽसावसौ पुरुषः सोऽहमस्मि वायुरनीलममृतमथेदं भस्मान्तज्ञे शरीरम् ॐ क्रतो स्मर कृतज्ञ स्मर क्रतो स्मर कृतज्ञ स्मर अग्नेनय सुपथाराये
अस्मान् विश्वानि देव वयुनानि विद्वान् युयो जस्मज्जोहुरानमे नो भूयिष्ठान्त्ये नम मुक्तिं विधेम पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते।